नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये कण्णूर् जिल्लायां वीधि शुनकस्य आक्रमणे 70 जने मारिते सति नूतनपरिहारमार्गं निर्दिशति कण्णूर् सामाजिक मन्त्री श्री कडनपल्ली रामचन्द्रन् महोदयः। सम्भ्रम्यमानान् शुनकान् निगृह्य अभयकेन्द्रेषु आनेतुं निर्देशः सः ददाति। एतदर्थं कण्णूर् महानगरप्रदेशे द्वौ कण्णूर् कण्टोन्मेण्ट् प्रदेशे एक अभयकेन्द्रमपि स्थापित्वा एव पद्धत्याः आरम्भः। शुनकानाम् आक्रमणात् सामान्यजनान् रक्षितुमेव तान् निर्गृह्य अभयकेन्द्रेषु आनीय तेषां बन्धीकरणं प्रतिरोध सूच्यौषधदान प्रभृति प्रवर्तनानि एकोपयितुं मृगसंरक्षणविभागाय दायित्वम् अदात्। निर्दिष्ट अंगमाली एरुमेली शबरी रेल्यान प्रवर्तनार्थं 300 एकड़ भूमिलाभार्थं DPR विज्ञापनं केरल सर्वकारः कृतवान् अस्ति। 1100 किलोमीटर दैर्घ्यरथ्यायाम् अंगमाली निस्थानात् आरभ्य कालडी रेल निस्थानं 7 किलोमीटर यावत् निस्थानमपि वर्षात् पूर्वमेव निर्मितम् आसीत्। कालडी देशात् आरभ्य कोट्टयम् जिल्लायाः रामपुरम रेल निस्थानं यावत् 70 किलोमीटर दैर्घ्यस्थलस्य निर्णयः करिष्यति। धन्यवादः।